सर्वेभ्यः नमस्कारः। लिब्रे आफीस् मध्ये सञ्चिकापरिष्करणावसरे ट्र्याक् परिवर्तनविषये विद्यमानेऽस्मिन् पाठे भवद्भ्यः स्वागतम्। पाठेऽस्मिन् वयं लिब्रे आफीस् रैटर् मध्ये सञ्चिकापरिष्करणं कथं भवति इति ज्ञास्यामः। अहं रेकॉर्ड चेंजेस् इति विकल्पस्य साहाय्येन सञ्चिकायाः विस्तृतपरिष्करणं कथं करणीयमिति एतावता एव स्थितां सञ्चिकाम् उद्घाट्य विवृणोमि। वैशिष्ट्यस्यास्य प्रयोगेन परिशीलनकर्ता टिप्पणीं कर्तुं, लेखं योजयितुं, तत्रस्थलेखं नाशयितुं, परिवर्तयितुं वा शक्नोति। अपि च एतत् सर्वं तस्यामेव सञ्चिकायां दृश्यते। एताः क्रियाः लेखकः सुलभतया द्रष्टुं शक्नोति, अपि च परिष्कारं स्वीकर्तुं वा निरस्तुं वा शक्नोति। एतेन सर्वं बहुधा परिशीलनीयमिति न भवति। अपि च यदा सञ्चिका रक्षिता भवति तदा टिप्पण्यः अपि रक्षिताः भवन्ति। अतः अधुना वयम् एतत् कथं कर्तव्यमिति पश्यामः। अत्र वयम् अस्माकम् आपरेटिंग् सिस्टम् रूपेण उबुन्तु लिनक्स 1004 अपि च लिब्रे आफीस् सूट् 334 इत्यस्य उपयोगं कुर्मः। अस्मिन् पाठे वयम् एतावता एव रक्षिते सञ्चिके उपयुञ्ज्महे। ते 7 reasons to adopt FOSS.odt, Government Support for FOSS in India.odt। रैटर् इत्यस्य आरम्भार्थं क्रमशः एप्लिकेशन्स्, आफीस्, लिब्रे आफीस् रैटर् इत्यत्र नुदन्तु। 7 reasons to adopt FOSS.odt इतीमम् उद्घाटयन्तु। रेकॉर्ड चेंजेस् इति विकल्पं व्यवस्थापयितुं क्रमशः एदित् अपि च चेंजेस् इति नुत्वा तत्र रेकॉर्ड इति विकल्पं चिन्वन्तु। शो इति विकल्पमपि चिन्वन्तु। एतेन प्रत्येकमपि परिष्कारः रक्षितः भवति। सञ्चिकायां द्वितीयांशं योजयामः। वयं द्वितीयांशं गत्वा लिनक्स इस् अ virus resistant operating system since each user has a distinct data space and cannot directly access the program files इति टङ्कयामः। Enter नुदन्तु। एतेन एतावता एव यः द्वितीयांशत्वेन अस्ति सः तृतीयांशः भवति। पश्यन्तु, अधुना अस्माभिः लिखितलेखः अपरवर्णे अस्ति। अस्य लेखस्य उपरि मौस् स्थापयन्तु। भवन्तः समयदिनाङ्काभ्यां सह Inserted श्रीरञ्जनी इति सन्देशं पश्यन्ति। अर्थात् सञ्चिका टिप्पणीकर्तॄन् सर्वान् सङ्गृह्णाति इति। अत्र लिब्रे आफीस् इत्यस्य संस्थापनसमये यत् नाम दत्तं तन्नाम दृश्यते। प्रथमपङ्क्त्याम् अवेलेबल इत्येतत् परिष्कुर्वन्तु। भवन्तः अत्र परिष्कारं पश्यन्तः सन्ति। प्रथमांशे विद्यमानं इत् कैन् बे इंस्टॉल्ड on all computers without restriction or needing to pay license fees to vendors इति वाक्यं नाशयन्तु। पश्यन्तु, अत्र यद् वाक्यं वयं नाशितवन्तः तद्वाक्यं नष्टं न अभवत्, किन्तु नाशयितुं सूचयन्ती काचित् रेखा दृश्यते। अधुना तस्योपरि कर्सर स्थापयन्तु। तत्र वयं समयदिनाङ्काभ्यां सह डिलीटेड् रञ्जनी इति सन्देशं पश्यामः। एवमेव योजनं, नाशनं, परिवर्तनम् इत्यादिभिः द्वारा वयं सञ्चिकामेकां परिष्कर्तुं शक्नुमः। एकामेव सञ्चिकाम् अनेके अपि परिष्कर्तुं शक्नुवन्ति। येलो रैटर प्रत्येकमपि परिष्कारं विविधवर्णैः द्योतयति। एतेन पाठकः विविधविमर्शकान् अभिज्ञातुं शक्नोति। परिष्कृतलेखस्य उपरि कर्सर नयनेनापि वयं परिष्कर्तृनाम द्रष्टुं शक्नुमः। अहमधुना गुरुः इत्यनेन एतावता एव परिष्कृतां सञ्चिकाम् उद्घाट्य इदं विवृणोमि। Government Support for FOSS in India.odt इति लेखसञ्चिकाम् उद्घाटयन्तु। अस्यां सञ्चिकायां वयम् एतावता एव कृतान् परिष्कारान् द्रष्टुं शक्नुमः। तेषामुपरि कर्सर नयनेन ते परिष्काराः गुरुः इत्यनेन कृताः इति ज्ञायते। अधः अपरमेकम् अंशम् एवं योजयन्तु। सीडीएसी, NIC, NRC FOSS are
institutions of Government of India which develop and promote FOSS. पश्यन्तु गुरुणा कृतपरिष्काराणां वर्णात् अधुना कृतपरिष्कारस्य वर्णः भिन्नः अस्ति। एतस्य उपरि कर्सर् नयनेन Inserted रञ्जनी इति सन्देशं वयं पश्यामः। एवमेव एकामेव सञ्चिकां बहवः परिष्कर्तुं शक्नुवन्ति। एतां सञ्चिकां न रक्षयित्वा पिदधतु। अधुना वयं लेखकः विमर्शकेन कृतं परिष्कारं कथं स्वीकरोति अथवा तिरस्करोति इति पश्यामः। अधुना अहमेव लेखकः इति चिन्तयन्तु। अपि च गवर्नमेंट सपोर्ट फोर FOSS in India.odt इत्यस्यां सञ्चिकायां गुरुणा कृतान् परिष्कारान् स्वीकुर्मः अथवा तिरस्कुर्मः। द्वितीयांशं गत्वा तत्र रीजन्स् इति नाशितस्य लेखस्य उपरि रैट क्लिक कृत्वा तत्र एक्सेप्ट चेंजेस् इति चिन्वन्तु। पश्यन्तु विमर्शकेन सूचिता नाशनप्रक्रिया अङ्गीकृता, लेखः नष्टः च। नीड्स् इति योजितलेखस्य उपरि रैट क्लिक कृत्वा एक्सेप्ट चेंजेस् इति चिन्वन्तु। पश्यन्तु विमर्शकेन सूचिता योजनप्रक्रिया अङ्गीकृता, लेखः युक्तः च। एवं विमर्शकेन सूचितपरिष्काराः स्वीकर्तुं निराकर्तुं वा शक्नुमः। प्रथमम् अंशं गत्वा तत्र The OpenOffice document standard has been notified under this policy इति नाशितलेखस्य उपरि रैट क्लिक कृत्वा तत्र Reject changes इति चिन्वन्तु। एतेन लेखः सामान्यलेखः भवति, अर्थात् विमर्शकेन सूचितं परिवर्तनं तिरस्कृतमिति। पञ्चमम् अंशं गत्वा तत्र गवर्नमेंट स्कूल्स in these states and in Orissa, Karnataka and Tamil Nadu learn Linux इति वाक्यस्योपरि रैट क्लिक कृत्वा तत्र रिजेक्ट चेंजेस् इति चिन्वन्तु। एतेन विमर्शकेन योजितं वाक्यं नष्टं भवति। एवं विमर्शकेन सूचितपरिष्काराः स्वीकर्तुं निराकर्तुं वा शक्नुमः। अन्ततः सर्वविधपरिष्काराणां स्वीकरणतिरस्करणानन्तरं क्रमशः एदित् अपि च चेंजेस् इत्यत्र गत्वा तत्र रेकॉर्ड अपि च शो इत्येतयोः द्वयोः कृते अपि स्थापितं चिह्नं निष्कासयन्तु। यदा चिह्नं निष्कासयामः तदा अग्रिमाः न केऽपि परिष्काराः दृश्यन्ते। सकलपरिवर्तनानि परिशील्य सञ्चिकां रक्षन्तु। एतेन विमर्शकस्य सर्वविधटिप्पण्यः सञ्चिकायाम् अन्विताः भवन्ति। एतेन वयम् अस्य पाठस्यान्तं प्राप्तवन्तः। अन्ते अभ्यासः। एकां सञ्चिकाम् उद्घाट्य तत्र रेकॉर्ड चेंजेस् मोड् मध्ये अक्षरदोषान् सम्यक् कुर्वन्तु। अहमत्र एतावता एव अभ्यासं रचितवान् अस्मि। अधस्थे लिंक मध्ये विद्यमानं वीडियो स्पोकेन ट्यूटोरियल् इत्यस्य सारांशं वदति। यदि भवतां समीपे उत्तमं बैंडविड्थ नास्ति तर्हि इदम् अवचित्य पश्यन्तु। अयं प्रकल्पः ट्यूटोरियल् उपयुज्य कार्यशालां चालयति। ये च ऑनलाइन परीक्षायाम् उत्तीर्णाः भवन्ति तेभ्यः प्रमाणपत्रमपि ददाति। अधिकं ज्ञातुं contact@spokentutorial.org इति अणुसङ्केताय लिखन्तु। स्पोकेन ट्यूटोरियल् प्रकल्पः टाक् टु अ टीचर इति प्रकल्पस्य भागः अस्ति। प्रकल्पमिमं राष्ट्रियसाक्षरता मिशन ICT MHRD भारतसर्वकारः इति संस्था समर्थितवती अस्ति। अधिकविवरणार्थं spoken-tutorial.org/nmeict-intro इत्यत्र पश्यन्तु। पाठस्यास्य अनुवादकः प्रवाचकश्च IIT बाम्बेतः वासुदेवः। धन्यवादः।